हरिः ॐ। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविराजितम् सर्वदाभीष्टदातारम् सतां मयि दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनूमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रैश्च पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रान् यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षात् जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासतीर्थपूज्यचरणविरचितम् यन्त्रोद्धारकमुख्यप्राणस्तोत्रम् सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।